वक्रतुण्डं वक्रतुण्डं च एकदन्तं द्वितीयकं बुद्धेयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुष्पदं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथा तदा दशमं तु विनायकम् एकादशं गणपति गजाननः द्वादशैतानि नामानि त्रिशतया पठन्नरा न च विघ्नभयं तस्य सर्वसिद्धिकरं परा लभते विद्या लभते धनं पुत्राते लभते पुत्रं मोक्षाते लभते गणपते संवत्सरेण सिद्धिं च लभते तत्संशया अष्टमे ब्रह्माणे व्यश्च लिखितवाय समन्वये तस्या विद्या भवेत् सर्वगणस्य प्रसादतः गणपतये नमो नमः सिद्धिविनायक नमो नमः अष्टविनायक नमो नमः गणपति बाप्पा मोरया गणपतये नमो नमः सिद्धिविनायक नमो नमः अष्टविनायक नमो नमः गणपति बाप्पा मोरया। अभिषेक